अथैकादशाधिकशततमः सर्गः। तासाम् विलपमानानाम् तदा राक्षसयोषिताम् ज्येष्ठपत्नी प्रियादीना भर्तारम् समुदैक्षत। दशग्रीवम् हतम् दृष्ट्वा रामेणाचिन्त्य कर्मणा पतिम् मन्दोदरी तत्र कृपणा पर्यदेवयत्। ननु नाम महाबाहो तव वैश्रवणानुजा क्रुद्धस्य प्रमुखे स्थातुम् त्रस्यत्यपि पुरन्दरः। ऋषयश्च महान्तोऽपि गन्धर्वाश्च यशस्विनः ननु नाम तवोद्वेगाच्चारणाश्च दिशो गताः। सत्वम् मानुषमात्रेण रामेण युधि निर्जितः। नव्यपत्रपसे राजन् किमिदम् राक्षसेश्वर कथम् त्रैलोक्यमाक्रम्य श्रिया वीर्येण चान्वितम् अविषह्यम् जघानत्वाम् मानुषो वनगोचरः। मानुषाणामविषये चरतः कामरूपिणः विनाशस्तव रामेण संयुगेनोपपद्यते। न चैतत्कर्म रामस्य श्रद्दधामि च मुमुखे सर्वतः समुपेतस्य तव तेनाभिमर्शनम्। अथवा रामरूपेण कृतान्तः स्वयमागतः मायान्तव विनाशाय विधाया प्रतितर्किता। अथवा वासवेन त्वम् धर्षितोऽसि महाबला वासवस्य तु का शक्तिस्त्वाम् द्रष्टुमपि संयुगे। महाबलम् महावीर्यम् देवशत्रुम् महौजसम् व्यक्तमेष महायोगी परमात्मा सनातनः। अनादिमध्यनिधनो महतः परमो महान् तमसः परमो धाता शङ्खचक्रगदाधरः। श्रीवत्सवक्षा नित्यः श्रीरजय्यः शाश्वतो ध्रुवः। मानुषम् रूपमास्थाय विष्णुः सत्यपराक्रमः। सर्वैः परिवृतो देवैर्वानरत्वमुपागतैः सर्वलोकेश्वरः श्रीमान् लोकानाम् हितकाम्यया। स राक्षसपरीवारम् देवशत्रुम् भयावहम् इन्द्रियाणि पुरा जित्वा जितम् त्रिभुवनम् त्वया। स्मरद्भिरिव तद्वैरमिन्द्रियैरेव निर्जितः यदैव हि जनस्थाने राक्षसैर्बहुभिर्वृतः। खरस्तु निहतो भ्राता तदा रामो न मानुषः यदैव नगरीम् लङ्काम् दुष्प्रवेशाम् सुरैरपि प्रविष्टो हनुमान् वीर्यात् तदैव व्यथिता वयम्। क्रियतामविरोधश्च राघवेणेति यन्मया उच्यमानो न गृह्णासि तस्येयम् युष्टिरागता। अकस्माच्चाभिकामोऽसि सीताम् राक्षसपुङ्गवा ऐश्वर्यस्य विनाशाय देहस्य स्वजनस्य च। अरुन्धत्या विशिष्टाम् ताम् रोहिण्याश्चापि दुर्मते सीताम् दर्शयतामान्याम् त्वया ह्यसदृशम् कृतम्। वसुधाया हि वसुधाम् श्रिया श्रीम् भर्तृवत्सलाम् सीताम् सर्वानवद्याङ्गीमरण्ये विजने शुभाम्। आनयित्वा तु ताम् दीनाम् छद्मनात्मस्वदूषणम् अप्राप्यतम् चैव कामम् मैथिली सङ्गमे कृतम्। पतिव्रतायास्तपसा नूनम् दग्धोऽसि मे प्रभो तदैव यन्न दग्धस्त्वम् दर्शयंस्तनुमध्यमाम्। देवा बिभ्यति ते सर्वे सेन्द्राः साग्निपुरोगमाः अवश्यमेव लभते फलम् पापस्य कर्मणः। भर्तः पर्यागते काले कर्ता नास्त्यत्र संशयः शुभकृच्छुभमाप्नोति पापकृत्पापमश्नुते। विभीषणः सुखम् प्राप्तस्त्वम् प्राप्तः पापमीदृशम् सन्त्यन्याः प्रमदास्तुभ्यम् रूपेणाभ्यधिकास्ततः। अनङ्गवशमापन्नस्त्वम् तु मोहान्न बुध्यसे न कुलेन न रूपेण न दाक्षिण्येन मैथिली। मयाधिका वा तुल्या वा तत्तु मोहान्न बुध्यसे। सर्वदा सर्वभूतानाम् नास्ति मृत्युरलक्षणः तव तद्वदयम् मृत्युर्मैथिलीकृतलक्षणः। सीतानिमित्तजो मृत्युस्त्वया दूरादुपाहृतः मैथिली सह रामेण विशोका विहरिष्यति। अल्पपुण्यात्वहम् घोरे पतिता शोकसागरे
कैलासे मन्दरे मेरौ तथा चैत्ररथे वने देवोद्यानेषु सर्वेषु विहृत्य सहिता त्वया विमानेनानुरूपेण यायाम्यतुलया श्रिया पश्यन्ती विविधान् देशांस्तांश्चित्रस्रगम्बरा भ्रंशिता कामभोगेभ्यः सास्मि वीरवधात्तव सैवान्येवास्मि संवृत्ताधिग्राज्ञाम् चञ्चलाम् श्रियम् हाराजन् सुकुमारम् ते शुभ्रुसुत्वक्समुन्नतम् कान्तिश्रीद्युतिभिस्तुल्यमिन्दुपद्मदिवाकरैः किरीटकूटोज्ज्वलितम् ताम्रास्यम् दीप्तकुण्डलम् मदव्याकुललोलाक्षम् भूत्वा यत्पानभूमिषु विविधस्रग्धरम् चारुवल्गुस्मितकथम् शुभम् तदेवाद्यतवैवम् हि वक्त्रम् न भ्राजते प्रभो रामसायकनिर्भिन्नम् रक्तम् रुधिरविस्रवैः विशीर्णमेदो मस्तिष्कम् रूक्षम् स्यन्दनरेणुभिः हा पश्चिमा मे सम्प्राप्ता दशा वैधव्यदायिनी या मयासीन्न सम्बुद्धा कदाचिदपि मन्दया पिता दानवराजो मे भर्ता मे राक्षसेश्वरः पुत्रो मे शक्रनिर्जेता इत्यहम् गर्विता भृशम् दृप्तारिमथनाः क्रूराः प्रख्यातबलपौरुषाः अकुतश्चिद्भयानाथा ममेत्यासीन्मतिर्ध्रुवा तेषामेवम् प्रभावाणाम् युष्माकम् राक्षसर्षभाः कथम् भयमसम्बुद्धम् मानुषादिदमागतम् स्निग्धेन्द्रनीलनीलम् तु प्रांशुशैलोपमम् महत् केयूराङ्गदवैदूर्यमुक्ताहारस्रगुज्ज्वलम् कान्तम् विहारेष्वधिकम् दीप्तम् सङ्ग्रामभूमिषु भात्याभरणभाभिर्यद्विद्युद्भिरिवतो यदः तदेवाद्य शरीरम् ते तीक्ष्णैर्नैकशरैश्चितम् पुनर्दुर्लभसंस्पर्शम् परिष्वक्तुम् न शक्यते श्वाविधः शललैर्यद्वद्बाणैर्लग्नैर्निरन्तरम् स्वर्पितैर्मर्मसुभृशम् सञ्छिन्नः स्नायुबन्धनम् क्षितौ निपतितम् राजन् श्यामम् वैरुधिरच्छवि वज्रप्रहाराभिहतो विकीर्ण इव पर्वतः हा स्वप्नः सत्यमेवेदम् त्वम् रामेण कथम् हतः त्वम् मृत्योरपि मृत्युस्याः कथम् मृत्युवशम् गतः त्रैलोक्यवसुभोक्तारम् त्रैलोक्योद्वेगदम् महत् जेतारम् लोकपालानाम् क्षेप्तारम् शङ्करस्य च दृप्तानाम् निग्रहीतारमाविष्कृतपराक्रमम् लोकक्षोभयितारम् च साधुभूतविदारणम् ओजसा दृप्तवाक्यानाम् वक्तारम् रिपुसन्निधौ स्वयूथभृत्यगोप्तारम् हन्तारम् भीमकर्मणा हन्तारम् दानवेन्द्राणाम् यक्षाणाम् च सहस्रशः निवातकवचानाम् तु निग्रहीतारमाहवे नैकयज्ञविलोप्तारम् त्रातारम् स्वजनस्य च धर्मव्यवस्थाभेत्तारम् माया स्रष्टारमाहवे देवासुरनृकन्यानामाहर्तारम् ततस्ततः शत्रुस्त्रीशोकदातारम् नेतारम् स्वजनस्य च लङ्काद्वीपस्य गोप्तारम् कर्तारम् भीमकर्मणा अस्माकम् कामभोगानाम् दातारम् रथिनाम् वरम् एवम् प्रभावम् भर्तारम् दृष्ट्वा रामेण पातितम् स्थिरास्मि या देहमिमम् धारयामि हतप्रिया शयनेषु महार्हेषु शयित्वा राक्षसेश्वरा इह कस्मात् प्रसुप्तोऽसि धरण्याम् रेणुगुण्ठितः यदा मे तनयः शस्तो लक्ष्मणेनेन्द्रजिद्युधि तदा त्वभिहता तीव्रमद्य त्वस्मिन्निपातिता साहम् बन्धुजनैर्हीना हीना नाथेन च त्वया विहीना कामभोगैश्च शोचिष्ये शाश्वतीः समाः प्रपन्नो दीर्घमध्वानम् राजन्नद्य सुदुर्गमम् नय मामपि दुःखार्ताम् न वर्तिष्ये त्वया विना कस्मात् त्वम् माम् विहायेह कृपणाम् गन्तुमिच्छसि दीनाम् विलपतीम् मन्दाम् किम् च मान्नाभिभाषसे
दृष्ट्वा न खल्वभिक्रुद्धो मामिहानवगुण्ठिताम् निर्गताम् नगरद्वारात् पद्भ्यामेवागताम् प्रभो पश्येष्टदारदारांस्ते भ्रष्टलज्जावगुण्ठनान् बहिर्निष्पतितान् सर्वान् कथम् दृष्ट्वा न कुप्यसि अयम् क्रीडासहायस्ते नाथो लालप्यते जनः न चैनमाश्वासयसि किम् वा न बहुमन्यसे यास्त्वया विधवा राजन् कृता नैकाः कुलस्त्रियः पतिव्रता धर्मरता गुरुशुश्रूषणे रताः ताभिः शोकाभितप्ताभिः शप्तः परवशम् गतः त्वया विप्रकृताभिश्च तदा शप्तस्तदा गतम् प्रवादः सत्यमेवायम् त्वाम् प्रतिप्रायशो नृप पतिव्रतानाम् नाकस्मात् पतन्त्यश्रूणि भूतले कथञ्चनामते राजन् लोकानाक्रम्य तेजसा नारी चौर्यमिदम् क्षुद्रम् कृतम् शौण्डीर्यमानिना अपनीयाश्रमाद्रामम् यन्मृगच्छद्मना त्वया आनीता रामपत्नी सा अपनीय च लक्ष्मणम् कातर्यम् च न ते युद्धे कदाचित् संस्मराम्यहम् तत्तु भाग्यविपर्यासान्नूनम् ते पक्वलक्षणम् अतीतानागतार्थज्ञो वर्तमानविचक्षणः मैथिलीमाहृताम् दृष्ट्वा ध्यात्वा निःश्वस्य चायतम् सत्यवाक्समहाबाहो देवरो मे यदब्रवीत् अयम् राक्षसमुख्यानाम् विनाशः प्रत्युपस्थितः कामक्रोधसमुत्थेन व्यसनेन प्रसङ्गिना निवृत्तस्त्वत्कृतेनार्थः सोऽयम् मूलहरो महान् त्वया कृतमिदम् सर्वमनाथम् राक्षसम् कुलम् न हि त्वम् शोचितव्यो मे प्रख्यातबलपौरुषः स्त्रीस्वभावात्तु मे बुद्धिः कारुण्ये परिवर्तते सुकृतम् दुष्कृतम् च त्वम् गृहीत्वा स्वाम् गतिम् गतः आत्मानमनुशोचामि त्वद्विनाशेन दुःखिता सुहृदाम् हितकामानाम् न श्रुतम् वचनम् त्वया भ्रातॄणाम् चैव कार्त्स्न्येन हितमुक्तम् दशानना हेत्वर्थयुक्तम् विधिवच्छ्रेयस्करमदारुणम् विभीषणेनाभिहितम् न कृतम् हेतुमत्वया मारीचकुम्भकर्णाभ्याम् वाक्यम् मम पितुस्तथा न कृतम् वीर्यमत्तेन तस्येदम् फलमीदृशम् नीलजीमूतसङ्काशपीताम्बरशुभाङ्गदा स्वगात्राणि विनिक्षिप्य किम् शेषे रुधिरावृतः प्रसुप्त इव शोकार्ताम् किम् माम् न प्रतिभाषसे महावीर्यस्य दक्षस्य संयुगेष्वपलायिनः यातु धानस्य दौहित्रीम् किम् माम् न प्रतिभाषसे उत्तिष्ठोत्तिष्ठ किम् शेषे नवे परिभवे कृते अद्य वै निर्भया लङ्काम् प्रविष्टाः सूर्यरश्मयः येन सूदयसे शत्रून् समरे सूर्यवर्चसा वज्रम् वज्रधरस्येव सोऽयम् ते सततार्चितः रणे बहुप्रहरणो हेमजालपरिष्कृतः परिघो व्यवकीर्णस्ते बाणैश्छिन्नः सहस्रधा प्रियामिवोपसङ्गृह्य किम् शेषे रणमेदिनीम् अप्रियामिव कस्माच्च माम् नेच्छस्यभिभाषितुम् धिगस्तु हृदयम् यस्या ममेदन्न सहस्रधा त्वयि पञ्चत्वमापन्ने फलते शोकपीडितम् इत्येवम् विलपन्ती सा बाष्पपर्याकुलेक्षणा स्नेहोपस्कन्न हृदया तदा मोहमुपागमत् कश्मलाभिहता सन्ना बभौ सा रावणोरसी सन्ध्यानुरक्ते जलदे दीप्ता विद्युदिवोज्ज्वला तथा गताम् समुत्थाप्य सपत्न्यस्ताम् भृशातुराः पर्यवस्थापयामासु रुदत्यो रुदतीम् भृशम् किम् तेन विदिता देवि लोकानाम् स्थितिरध्रुवा दशाविभागपर्याये राज्ञाम् वै चञ्चला स्त्रियः इत्येवमुच्यमाना सा सशब्दम् प्ररुरोदः स्नपयन्ती तदास्त्रेण स्तनौ वक्त्रम् सुनिर्मलम् एतस्मिन्नन्तरे रामो विभीषणमुवाचः संस्कारः क्रियताम् भ्रातुस्त्रीगणः परिसान्त्वयताम्
तमुवाच ततो धीमान् विभीषण इदम् वचः विमृश्य बुद्ध्या धर्मज्ञो धर्मार्थसहितम् हितम् त्यक्तधर्मव्रतम् क्रूरम् नृशम् समनृतम् तथा नाहमर्हामि संस्कर्तुम् परदाराभिमर्शनम् भ्रातृरूपो हि मे शत्रुरेष सर्वाहिते रतः रावणो नार्हते पूजाम् पूज्योऽपि गुरुगौरवात् नृशंस इति माम् राम वक्ष्यन्ति मनुजा भुवि श्रुत्वा तस्या गुणान् सर्वे वक्ष्यन्ति सुकृतम् पुनः तच्छ्रुत्वा परमप्रीतो रामो धर्मभृताम्बरः विभीषणमुवाचेदम् वाक्यज्ञम् वाक्यकोविदः तवापि मे प्रियम् कार्यम् त्वत्प्रभावान्मया जितम् अवश्यम् तु क्षमम् वाच्यो मया त्वम् राक्षसेश्वर अधर्मानृतसंयुक्तः कामम् त्वेष निशाचरः तेजस्वी बलवान् शूरः सङ्ग्रामेषु च नित्यशः शतक्रतुमुखैर्देवैः श्रूयते न पराजितः महात्मा बलसम्पन्नो रावणो लोकरावणः मरणान्तानि वैराणि निर्वृत्तम् नः प्रयोजनम् क्रियतामस्य संस्कारो ममाप्येष यथा तव त्वत्सकाशान्महाबाहो संस्कारम् विधिपूर्वकम् क्षिप्रमर्हति धर्मेण त्वम् यशोभाग् भविष्यसि राघवस्य वचः श्रुत्वा त्वरमाणो विभीषणः संस्कारयितुमारेभे भ्रातरम् रावणम् हतम् स प्रविश्य पुरीम् लङ्काम् राक्षसेन्द्रो विभीषणः रावणस्याग्निहोत्रम् तु निर्यापयति सत्वरम् शकटाम् दारुरूपाणि अग्नीन् वैयाजकांस्तथा तथा चन्दनकाष्ठानि काष्ठानि विविधानि च अगरूणि सुगन्धीनि गन्धांश्च सुरभींस्तथा मणिमुक्ता प्रवालानि निर्यापयति राक्षसः आजगाममुहूर्तेन राक्षसैः परिवारितः ततो माल्यवता सार्धम् क्रियामेव चकारसः सौवर्णीम् शिबिकाम् दिव्यामारोप्य क्षौमवाससम् रावणम् राक्षसाधीशमश्रुवर्णमुखाद्विजाः तूर्यघोषैश्च विविधैस्तुवद्भिश्चाभिनन्दितम् पताकाभिश्च चित्राभिः सुमनोभिश्च चित्रिताम् उत्क्षिप्य शिबिकाम् ताम् तु विभीषणपुरोगमाः दक्षिणाभिमुखाः सर्वे गृह्य काष्ठानि भेजिरे अग्नयो दीप्यमानास्ते तदा ध्वर्युसमीरिताः शरणाभिगताः सर्वे पुरस्तात्तस्य ते ययुः अन्तःपुराणि सर्वाणि रुदमानानि सत्वरम् पृष्ठतोऽनुययुस्तानि प्लवमानानि सर्वतः रावणम् प्रयते देशे स्थाप्यते वृषदुःखिताः चिताम् चन्दनकाष्ठैश्च पद्मकोशीरचन्दनैः ब्राह्म्या संवर्तयामासूराङ्कवास्तरणावृता प्रचक्रूराक्षसेन्द्रस्य पितृमेधमनुत्तमम् वेदिम् च दक्षिणा प्राचीम् यथास्थानम् च पावकम् पृषदाज्येन सम्पूर्णम् स्रुवम् स्कन्धे प्रचिक्षिपुः पादयोः शकटम् प्रापुरूर्वोश्चोलूखलम् तदा दारुपात्राणि सर्वाणि अरणिम् चोत्तरारणिम् दत्त्वा तु मुसलम् चान्यम् यथास्थानम् विचक्रमुः शास्त्रदृष्टेन विधिना महर्षिविहितेन च तत्र मेध्यम् पशुम् हत्वा राक्षसेन्द्रस्य राक्षसाः परिस्तरणिकाम् राज्ञो घृताक्ताम् समवेशयन् गन्धैर्माल्यैरलङ्कृत्य रावणम् दीनमानसाः विभीषणसहायास्ते वस्त्रैश्च विविधैरपि लाजैरवकिरन्ति स्म बाष्पपूर्णमुखास्तथा सददौ पावकम् तस्य विधियुक्तम् विभीषणः स्नात्वा चैवार्द्रवस्त्रेण तिलान् दर्भविमिश्रितान् उदकेन च सम्मिश्रान् प्रदाय विधिपूर्वकम् तास्त्रियोऽनुनयामास सान्त्वयित्वा पुनः पुनः गम्यतामिति ताः सर्वा विविशुर्नगरम् ततः प्रविष्टासु पुरीम् स्त्रीषु राक्षसेन्द्रो विभीषणः रामपार्श्वमुपागम्य समतिष्ठद्विनीतवत्
रामोऽपि सह सैन्येन स सुग्रीवः स लक्ष्मणः हर्षम् लेभे रिपुम् हत्वा वृत्रम् वज्रधरो यथा ततो विमुक्त्वा सशरम् शरासनम् महेन्द्रदत्तम् कवचम् स तन्महत् विमुच्य रोषम् रिपुनिग्रहात् ततो रामः स सौम्यत्वमुपागतोरिह इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 11अधिकशततमः सर्गः।